अथ सप्तदशः सर्गः। वृक्षवानरोत्पत्तिः। पुत्रत्वं तु गते विष्णोराज्ञस्तस्य महात्मनः। उवाचा देवताः सर्वाः स्वयंभूर्भगवानिदं सत्यसन्धस्य वीरस्य सर्वेषां नो हितैषिणः। विष्णोः सहायान् बलिनः सृजध्वं कामरूपिणः। मायाविदश्च शूरांश्च वायुवेगसमाञ्जवे नयज्ञान् बुद्धिसम्पन्नान् विष्णुतुल्यपराक्रमान् असंहार्यानुपायज्ञान् सिंहसंहननान्वितान् सर्वास्त्रगुणसम्पन्नान् अमृतात्प्राशनानिव। अप्सरःसु च मुख्यासु गन्धर्वीणां तनूषु च किन्नरीणां च गात्रेषु वानरीणां तनूषु च यक्षापन्नगकन्यासु ऋषिविद्याधरीषु च सृजध्वं हरिरूपेण पुत्रांस्तुल्यपराक्रमान्। पूर्वमेवा मया सृष्टो जाम्बवान् वृक्षपुङ्गवः जृम्भमाणस्य सहसा मम वक्त्रादजायत। ते तथोक्ता भगवता तत्प्रतिश्रुत्य शासनं जनयामासुरेवं ते पुत्रान् वानररूपिणः। ऋषयश्च महात्मानः विद्याधरोरगाः चारणाश्चासुतान् वीरान् ससृजुर्वनचारिणः। वानरेन्द्रं महेन्द्राभामिन्द्रो वालिनमात्मजं सुग्रीवं जनयामासा तपनस्तपतां वरः। बृहस्पतिस्त्वजनया तारं नाम महाहरिं सर्ववानरमुख्यानां बुद्धिमन्तमनुत्तमं धनदस्य सुतः श्रीमान् वानरो गन्धमादनः। विश्वकर्मा त्वजन्नलयं नाम महाहरिं पावकस्य सुतः श्रीमान् नीलोऽग्निसदृशप्रभः तेजसा यशसा वीर्यादत्यरिच्यत वीर्यवान् रूपद्रविणसम्पन्नान् अश्विनौ रूपसम्मतौ मैन्दं च द्विविधं चैव जनयामासुतः स्वयं वरुणो जनयामासा सुषेणं नाम वानरं शरभं जनयामासा पर्जन्यस्तु महाबलं मारुतस्यात्मजः श्रीमान् हनुमन्नाम वानरः वज्रसंहननोपेतो वैनतेयसमोजवे सर्ववानरमुख्येषु बुद्धिमान् बलवानपि ते सृष्टा बहुसाहस्रादशग्रीववधे रताः अप्रमेयबला वीरा विक्रान्तः कामरूपिणः ते गजाचलसङ्काशा वपुष्मन्तो महाबलाः वृक्षवानरगोपुच्छाः क्षिप्रमेवाभिजग्निरे यस्य देवस्य यद्रूपं वेषो यश्च पराक्रमः अजायत समं तेन तस्य पृथक् पृथक् गौलाङ्गुलीषु चोत्पन्नाः केचित् सम्मतविक्रमाः वृक्षीषु च तथा जाता वानरः किन्नरीषु च देवा महर्षि गन्धर्वास्ताक्ष्या यक्षयशस्विनः नागाः किंपुरुषाश्चैव सिद्ध्यविद्याधरोरगाः बहवो जनयामासुर्हृष्टास्तत्र सहस्रशः चारणाश्चासुतान् वीरान् ससृजुर्वनचारिणः वानरान् सुमहाकायान् सर्वान् वै वनचारिणः अप्सरसु च मुख्यासु तथा विद्याधरीषु च नागकन्यासु च तथा गन्धर्वीणां तनूषु च कामरूपबलोपेता यथा कामं विचारिणः सिंहशार्दूलसदृशा दर्पेण च मलेन च शिलाप्रहरणाः सर्वे पादपयोधिनः नखदंश्रायुधाः सर्वे सर्वास्त्रकोविदाः विचालयेयुः शैलेन्द्रान् भेदयेयुस्थिरान् द्रुमान् क्षोभयेयुश्च वेगेन समुद्रं सरितां पतिं धारयेयुः क्षितिं आप्लवेयुर्महार्णवं नभस्थलं विषेयुश्च गृह्णीयोरपि तोयदान् गृह्णीयोरपि मातङ्गान् मत्तान् प्रव्रजतो वने नर्दमानाश्च नादेन पातयेर्युर्विहङ्गमान् ईदृशानां प्रसूतानि हरीणां कामरूपिणां शतसहस्राणि यूथपानां महात्मनां ते प्रधानेषु यूथेषु हरीणां हरियूथपाः
बभुवोर्यूथपः श्रेष्ठा वीरांश्चा जनयन् हरीन् अन्ये रुक्षवतः प्रस्थानुपतस्तुः सहस्रशः अन्ये नानाविधान् शैलान् भेजिरे काननानि च सूर्यपुत्रं च सुग्रीवं शक्रपुत्रं च वालिनं भ्रातरावुपतस्तस्ते सर्वे च हरियूथपाः नलं नीलं हनुमानं स्तन्यं हनुमांस्तमन्यांश हरियूथपाः ते तार्क्ष्यबलसम्पन्नाः सर्वे युद्धविशारदाः विचरन्तोर्दयन् दर्पात् सिंहव्याघ्रामहोरगान् तंश सर्वान् महाबाहुर्वाली विपुलविक्रमः जुगोपभुजवीर्येण रुक्षगोपुच्छवानरान् तैरियं पृथिवीशूरैः सपर्वतवनार्णवान् कीर्णा विविधसंस्थानैः नानाव्यञ्जनलक्षणैः तैर्मेघवृन्दाचलकूटकल्पैः महाबलैवानरयूथपालैः बभूवभूर्भिर्मशरीररूपैः समावृता रामसहायहेतोः तैर्मेघवृन्दाचलकूटकल्पैः महाबलैवानरयूथपालैः बभूवभूर्भिर्मरशरीररूपैः समावृता रामसहायहेतोः। ॐ तत्सदिति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे रुक्षवानरोत्पत्ति नाम सप्तदशः सर्गः अथ अष्टादशः सर्गः श्रीरामाद्यवतारः निवृत्ते तु कृतौ तस्मिन् हयमेधे महात्मनः प्रतिगृह्यासुराभागान् प्रतिजग्मुर्यथागतं समाप्ता दीक्षा नियमः पत्नीगणसमन्वितः प्रविवेशापुरीं राजा सभृत्या बलवाहनः यथार्हं पूजितास्तेन राज्ञा वै पृथिवीश्वराः मुदिताः पर्यर्देशान् प्रणम्य मुनिपुङ्गवं श्रीमतां गच्छतां तेषां स्वपुराणि पुरात्ततः बलानि राज्ञां शुभ्राणि प्रहृष्टानि चकाशिरे गतेषु पृथिवीशेषु राजा दशरथस्तदा प्रविवेशापुरीं श्रीमान् पुरस्कृत्य द्विजोत्तमान् शान्ताया प्रययौ सार्धं ऋष्यशृङ्गः सुपूजितः अन्वीयमानो राज्ञाथा सानुयात्रेण धीमता एवं विसृज्य तान् सर्वान् राजा सम्पूर्णमानसः उवासा सुखितस्तत्र पुत्रोत्पत्तिं विचिन्तयन् ततो यज्ञे समाप्ते तु ऋतूनां षट्समत्युयः ततश्च द्वादशे मासे चैत्रे नावमिके तिथौ नक्षत्रे दैवत्ये स्वोच्छं संस्थेषु पञ्चसु ग्रहेषु कर्कटे लग्ने वाक्पताविन्दुना सह प्रोद्यमाने जगन्नाथं सर्वलोकनमस्कृतं कौसल्या जनयद्रामं सर्वलक्षणसंयुतं विष्णोरर्धं महाभागं पुत्रमैक्षाकुवर्धनं कौसल्या शुशुभे तेन पुत्रेणामिततेजसा यथा वरेण अदितिर्वज्रपाणिना भरतो नाम कैकेय्यां जग्ने सत्यपराक्रमः साक्षात् विष्णोश्चतुर्भागः सर्वैः समुदितो गुणैः अथ लक्ष्मणशत्रुघ्नौ सुमित्रा जनयत्सुतौ सर्वास्त्राकुशलौ वीरौ विष्णोरर्धसमन्वितौ पुष्ये जातस्तु भरतो मीनलग्ने प्रसन्नधीः सार्पे जातौ तु सौमित्री कुलीरेभ्युदिते ग्रवो राज्ञः पुत्रा महात्मानश्चत्वारो जग्निरे पृथक् गुणवन्तोऽनुरूपाश्चारुच्या प्रोष्ठपदोपमाः जगुः कलं च गन्धर्वा नृतुश्चाप्सरो गणाः देवदुन्दुभयो नेदुः पुष्पवृष्टिश्च खाच्युता उत्सवश्च महानासीदयोध्यायां जनाकुलः रथ्याश्च जनसम्बाधा नटनर्तकसङ्कुलाः गायनैश्च विरावीण्यो वादनैश्च तथा परैः विरेजुर्विपुलास्तत्र सर्वरत्नसमन्विताः प्रदेयां ददौ राजा सूतमागधमन्दिनां ब्राह्मणेभ्यो ददौ वित्तं
गोधनानि सहस्रशः अतीत्यैकादशाहं तु नामकर्म तथा करोत् ज्येष्ठं रामं महात्मानं भरतं कैकेयीसुतं सौमित्रीं लक्ष्मणमिति शत्रुघ्नम् अपरं तथा वसिष्ठः परमप्रीतो नामानि कृतवांस्तदा ब्राह्मणान् भोजयामासा पौरान् जानपदानपि अददात् ब्राह्मणानां च रत्नौघाममितं बहु तेषां जन्मक्रियादीनि सर्वकर्माण्यकारयत् तेषां केतुरिव ज्येष्ठो रामो रतिकरः पितुः बभूव भूयो भूतानां स्वयंभूरिव सम्मतः सर्ववेदविदः शूराः सर्वे लोकहिते रताः सर्वे ज्ञानोपसम्पन्नाः सर्वे समुदिता गुणैः तेषामपि महातेजा रामः सत्यपराक्रमः इष्टः सर्वस्य लोकस्य शशाङ्का इव निर्मलः गजस्कन्धेष्वपृष्ठे च रथाचर्यासु सम्मतः धनुर्वेदे च निरतः पितृशुश्रूषणे रतः बाल्यात् प्रभृति सुस्निग्धो लक्ष्मणो लक्ष्मीवर्धनः रामस्यालोकरामस्य भ्रातृज्येष्ठस्य नित्यशः सर्वप्रियकरस्तस्य रामस्यापि शरीरतः लक्ष्मणो लक्ष्मीसम्पन्नो बहिः प्राण इवापरः न च तेना विना निद्रां लभते पुरुषोत्तमः मृष्टमन्नमुपानीतामश्नाति न हि तं विना यदा हि हयमारूढो मृगयां याति राघवः तदैनं पृष्ठतोऽभ्येति सदनुः परिपालयन् भरतस्यापि शत्रुघ्नो लक्ष्मणावरजो हि सः प्राणैः प्रियतरो नित्यं तस्य चासीत् तथा प्रियः स चतुर्भिर्महाभागैः पुत्रैः दशरथः प्रियैः बभूव परमप्रीतो देवैरिव पितामहः ते यदा ज्ञानसम्पन्नाः सर्वे समुदिता गुणैः ह्रीमन्तः कीर्तिमन्तश्च सर्वज्ञा दीर्घदर्शिनः तेषामेवं प्रभावाणां सर्वेषां दीप्ततेजसां पिता दशरथो हृष्टो ब्रह्मालोकाधिपो यतः ते चापि मनुजव्याघ्रा वैदिकाध्ययने रताः पितृशुश्रूषणरता धनुर्वेदे च निष्ठिताः अथ राजा दशरथास्तेषां दारक्रियां प्रति चिन्तयामास धर्मात्मा सोपाध्यायः स बान्धवः तस्य चिन्तयमानस्य मन्त्रिमध्ये महात्मनः अभ्यागच्छन् महातेजा विश्वामित्रो महामुनिः स राज्ञो दर्शनाकाङ्क्षी द्वाराध्यक्षानुवाचः शीघ्रमाख्यातमां प्राप्तं कौशिकं गाधिनः सुतं तच्छ्रुत्वा वचनं तस्य राज्ञो वेश्म प्रदद्रुवुः सम्भ्रान्तमनसः सर्वे तेन वाक्येन चोदिताः ते गत्वा राजभवनं विश्वामित्रमृषिं तदा प्राप्तमावेदयामासुर्नृपायैक्ष्वाकवे तदा तेषां तद्वचनं श्रुत्वा सपुरोधा समाहितः प्रत्युज्जगामातं हृष्टो ब्राह्मणामिव वासवः तं दृष्ट्वा ज्वलितं दीप्त्या तापसं संशितव्रतं प्रहृष्टवदनो राजा ततोर्घ्यामुपहारयत् स राज्ञः प्रतिगृह्यार्घ्यं शास्त्रदृष्टेन कर्मणा कुशलं चाव्ययं चैव पर्यपृच्छन्नराधिपं पुरे कोशे जनपदे बान्धवेषु सुहृत्सु च कुशलं कौशिको राज्ञः पर्यपृच्छन् सुधार्मिकः अपि ते सनन्तः सर्वे सामन्तरिपवोजिताः दैवं च मानुषं चापि कर्म ते साध्वनुष्ठितम् वसिष्ठं च समागम्य कुशलं मुनिपुङ्गवः ऋषींश्चान्यान् यथा न्यायं महाभागानुवाचः ते सर्वे हृष्टमनसास्तस्य राज्ञो निवेशनं विविशुः पूजितास्तत्र निषेधुश्च यथार्हतः अथा हृष्टमना राजा विश्वामित्रं महामुनिम् उवाच परमोदारो हृष्टस्तमभिपूजयन् यथामृतस्य सम्प्राप्तिर्यथा वर्षमनोदके यथा सदृशदारेषु पुत्रजन्मप्रजस्य च प्रणष्टस्य यथा लाभो यथा हर्षो महोदये
तथैवागमनं मन्ये स्वागतं ते महामुने कञ्चते परमं कामं करोमि किमु हर्षितः पात्रभूतोऽसि मे ब्रह्मन् दिष्ट्या प्राप्तोऽसि धार्मिक अद्य मे सफलं जन्मा जीवितं च सुजीवितं पूर्वं राजर्षिशब्देन तपसा द्योतितप्रभः ब्रह्मर्षित्वमनुप्राप्तः पूज्योऽसि बहुधा मया तदद्भुतमिदं ब्रह्मन् पवित्रं परमं मम शुभक्षेत्रगतश्चाहं तव सन्दर्शनात् प्रभो ब्रूहि यत्प्रार्थितं तुभ्यं कार्यमागमनं प्रति इच्छाम्यानुगृहीतोऽहं त्वदर्थपरिवृद्धये कार्यस्य न विमर्शं चागन्तुमर्हसि कौशिक कर्ता चाहमशेषेण दैवतं हि भवान् मम चायमनुप्राप्तो महानभ्युदयो द्विज तवागमनजः कृत्स्नो धर्मश्चानुत्तमो मम इति हृदयसुखं निशम्य वाक्यं श्रुतिसुखमात्मवता विनीतमुत्तमम् प्रथितगुणयशा गुणैर्विशिष्टः परमऋषिः परमं जगामहर्षम् इति हृदयसुखं निशम्य वाक्यं श्रुतिसुखमात्मवत विनीतमुक्तं प्रथितगुणयशा गुणैर्विशिष्टः परमऋषिः परमं जगामहर्षम् ॐ तत्सदिति श्रीमद्रामायणे वाल्मीकये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे श्रीरामाद्यावतारो नाम 18 सर्गः।